देवी भागवतं मणिद्वीपवर्णन द्वादशस्कन्धम् एकादशोऽध्यायः। व्यास उवाच पुष्परागमयादग्रे कुङ्कुमारुण विग्रहः पद्मरागमयः सालो मध्ये भूषैच्छवा तादृशी दशयोजनवां दैर्घ्ये गोपुरद्वार संयुतः तन्मणिस्तम्भसंयुक्ता मण्डपाः शतशोऽनुपा मध्ये भुवि समासीनाच्युतुः षष्टिमिताः कलाः नानायुधधरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्तासां तु ततल्लोकास्य नायकाः समन्तात् पद्मरागस्य परिवार्यस्थिताः सदा स्वस्वलोकजनैर्जुष्टाः स्वस्ववाहनहेतिभिः तासां नामानि वक्ष्यामि शृणुत्वं जनमेञ्जय पिङ्गलाक्षी विशालाक्षी समृद्धि वृद्धिरेव च श्रद्धा स्वाहा स्वदा भिक्षा माया संज्ञा वसुन्धरा त्रिलोकधात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युत प्रिया विमला चामला तद्वदरुणी पुनरारुणी प्रकृतिः विकृतिः सृष्टिः स्थितिः संहृतिरेव च संध्या माता सती हंसी मर्दिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यन्या सुरासुरविमर्दिनी लम्बोष्टी चोर्दकेशी च बहुशीर्षा वृकोदरी रथरेखा ह्वया पच्छच्छसिरेखा तथा परा गगनवेगा पवनवेगा चैव ततः परम् अग्रे भुवनपाला शतत्पच्छान् मदनातुरा अनङ्गानङ्गमदना तथैवानङ्गमेखला अनङ्गकुसुमा पश्चाद्विश्वरूपा सुराधिका क्षयङ्करी भवेच्छक्ति रक्षोभ्या च ततः परम् सत्यवादिन्यथा प्रोक्ता बहुरूपा शुचिव्रता उदाराख्या च वागीसी चतुष्षष्टिमिताः स्मृताः ज्वलजिह्वाननः सर्वावमन्त्यो वह्निमुलम्बनं जलं पिबामः सकलं संहारामो विभावसुम् पवनं स्तम्भयामोद्य भक्षायोमोऽखिलं जगत् इति वाचं सङ्गिरते क्रोधा संरक्तलोचनाः चापबाणधराः सर्वायुधा एवोत्सुकाः सदा दंष्ट्राकटकटारवैर्भद्रीकृतद्विमुखाः पिङ्गोर्ध्वाकेश्यः सम्प्रोक्ता चापबाणाकराः सदा शताक्षौहिणाक सेनाप्येकैकस्याः प्रकीर्तिता एकैकशक्ते हि सामर्थ्यं लक्षब्रह्माण्डनाशने शताक्षौहिणाकासेना तादृशी नृपसत्तमा किं न कुर्याज्जगत्यस्मिन्न शक्यं वक्तुमेव तत् सर्वापि युद्धसामग्री तस्मिन् साले स्थिता मुने रथानां गणना नास्ति हयानां करिणां तथा
शस्त्राणां गणना तद्वद्गणनां गणना तथा पद्मरागमयादग्रे गोमेधमणिनिर्मितः दशयोजनदैर्घ्येण प्राकारो वर्तते महान् भास्वज्जपाप्रसूनाभो मज्जभूस्तस्य तादृशी गोमेधकल्पितान्येव तद्वासी सदनानि च पक्षिणः सम्भवर्याच्च वृक्षव्यापः सरसांसि च गोमेधकल्पिता एव कुङ्कुमारुणु विग्रहः तन्मध्यस्य महादेव्यो द्वात्रिशं शक्तयः स्मृताः नानाशस्त्रप्रहरण गोमेधमणिभूषिताः प्रत्येकलोकवासिन्यः परिवार्य समन्ततः गोमेधसाले सन्नधा पिशाच वदना नृपा स्वर्लोकवासिभिर्नित्यं पूजिता चक्रबाहवः क्रोधरक्तेक्षणा भिन्दी पचच्छिन्दी दहेति च वदन्ति सततं वाचं युद्धोत् सुखहृदान्तराः एकैकस्य महाशक्ते दशाक्षौहिणाका मता सेना तत्रप्याकशक्तिर्लक्षब्रह्माण्डनाशिनी तादृशीनां महासेना वर्णनीया कथं नृपा रथानां नैव गणानां वाहनां तथैव च सर्वयुद्धसमारम्भस्तत्र देव्या विराजिते तासां नामानि वक्ष्यामि पापनाशकराणि च विद्याह्रीपुष्टयः प्रज्ञा सिनीवाली कुहुस्तदा रुद्रवीर्या प्रभानन्दा पोषिणी बुद्धिदा शुभा कालरात्रि महारात्रि भद्रकाली कपर्धिनी विकृतिर्दण्डिमुण्डिन्यौ सेतुखण्डा विखण्डिनी निशुम्भशुम्भमधिनी महिषासुरमर्दिनी इंद्राणि चैव रुद्राणि शङ्करार्धशरीरिणी नारी नारायणी चैव त्रिशूलिन्यपि पालिनी अंबिकाह्लादिनी पश्चात्येवं शक्तयः स्मृताः यद्येता कुपिता देव्यास्तथा ब्रह्माण्डनाशनम् पराजयो न चैतासां कदाचित् क्वचिदस्ति गोमेधकमयादग्रे त्वज्वज्रमणिनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वार संयुतः कपाटशृङ्खलाबद्धो नववृक्षसमुज्ज्वलः सालस्थन्मध्यभूम्यादिसर्वं हीरमयं स्मृतं गृहाणि वीथयोरध्य महामार्गं गुणानि च वृक्षालवालतरवः सारङ्ग अपि तादृशाः दीर्घिकाश्रेणयो व्याप्तस्तडागाः कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ती परिचारिकाः एकैका लक्षदासीभिः सेविता मदगर्विताः तालावृतन्दरा काचिच्चाकाढ्यकाराम्बुजाः काचित्ताम्बूलपात्राणि धारयन्त्योति गर्विताः काचिच्छत्रधारिण्यः चामराणां विदारिकाः नानावस्त्रधराः काचित् पुष्पकराम्बुजाः नानादर्शकराः काचित् कुङ्कुमलेपनं धारयन्त्यः कज्जलं च
सिन्धूरचषकं पराः काच्छीचित्रकः निर्मात्र्यः पादसंवाहने रताः काचित्तु भूषाकारिण्यो नानाभूषधराः पराः पुष्पभूषणनिर्मात्र्यः पुष्पशृङ्गारकारिकाः नानाविलासचतुरा बह्वय एवं विधाः पराः निबद्धपरिधानीया युवत्यः सकला अपि देवी कृपाले सवसत्तुच्छीकृत जगत्त्रयाः एतादूच्यः स्मृता देव्याः शृङ्गारमदगर्विताः तासां नमामि वक्ष्यामि शृणु मे नृपसत्तमा अनङ्गरूपा प्रथमाप्यनङ्गमदना परा तृतीया तु ततः प्रोक्ता सुन्दरी मदनातुरा ततो भुवनवेगा स्यात् तथा भुवनपालिका स्यात् सर्वशिशिरानङ्गवेदनानङ्गमेखला विद्युद्धामसमानाङ्ग्यः कण्वत्काञ्चीगुणान्विताः रणन्मञ्जीरचरणा बहिरन्तरितस्ततः धावमानस्तु शोभन्ते सर्वविद्युल्लतोपमाः कुशलाः सर्वकार्येषु वेत्रहस्ताः समन्ततः अष्टदिक्षु तथैतासां प्राकारात् बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः वज्रशाला तदग्रभागे सालो वैडूर्यनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैदूर्यभूमिः सर्वापि गृहिणी विविधानि च वीथ्योरध्या महामार्गाः सर्वे वैदूर्यनिर्मिताः वापीकूपतडागाच्च स्रवन्तीनां तटानि च वालूका चैव सर्वापि वैदूर्यमणिनिर्मिता तत्राक्षदिक्षु परितो ब्राह्म्यादीनां च मण्डलं निजैर्गणैः परिवृतं भ्राजतेऽनुपसत्तमा प्रतिब्रह्माण्डमातॄणां ताः समष्टयायीरिताः ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणि चामुण्डाः सप्तमातरः अष्टमी तु महालक्ष्मीर्नाम्ना प्रोक्तास्तु मातरः ब्रह्मरुद्रादिदेवानां समाकारा स्तुताः स्मृताः जगत्कल्याणकारिण्यः स्वस्वसेना समावृताः तत्सालस्य चतुर्द्वारषु वाहनानि महीषितुः सज्जानि नृपते सन्ति सालङ्कारिणि नित्यशः दन्तिनः कोटिसो वाहः कोटिशः शिबिकास्तथा हंसाः सिंहाच्च गरुडा मयूरवृषभास्तथा तैर्युक्ताः स्यन्दनास्तद्वत्कोटिसो नृपनन्दना पार्षिण्याग्राहसंयुक्ता ध्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्वान्वितानि च नानावादित्रयायुक्तानि महाध्वजायुतानि च वैदूर्यमणिसालस्याप्याग्रे सालः परः स्मृतः दशयोजनतुङ्गो सावीन्द्र नीलास्म
निर्मितः तन्मध्यभूस्तथा वीद्यो महामार्गा गृहाणि च वापीकूपतडागाच्च सर्वे तन्मणिनिर्मिताः तत्र पद्मतु सम्प्रोक्तं बहुयोजन विस्तृतं षोडशारं दीप्यमानं सुदर्शनमिवापरम् तत्र षोडशशक्तीनां स्थानानि विविधानि च सर्वोपस्करयुक्तानि समृद्धानि वसन्ति तासां नामानि वक्ष्यामि शृणु मे नृपसत्तमा कराळे विकराळे च तथोमा च सरस्वती श्रीदुर्गोषा तथा लक्ष्मीः स्मृतिश्चैव स्मृतिधृतिः श्रद्धा मेधामतिः कान्तिरार्या षोडशशक्तयः नीलजीमूतसङ्काशाः करवालकराम्बुजाः समाहखेटकधारिण्यो युद्धोपक्रान्तमानसाः सेनान्यः सकलायेताः श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्डसंस्थानां शक्तीनां नायकाः स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी शक्योपबृंहिताः नानारथसमारूढा नानाशक्तिभिरन्विताः एतत् पराक्रमं वक्तुं सहस्रासोऽपि न क्षमः इन्द्रनीलमहासालादग्रे तु बहु विस्तृतः मुक्ताप्राकार उदितो दशयोजनधैर्यवान् मध्यभूः पूर्वत् प्रोक्ता तन्मध्येष्टदलाम्बुजम् मुक्तामणिगणाकीर्णं विस्तृतं तु सकेसरम् तत्र देवी समाकार देव्यायुधधराः सदा सम्प्रोक्ता अष्टमन्त्रिण्यो जगद्वर्ता प्रबोधिकाः देवी समानभोगास्ता इङ्गितज्ञास्तु पण्डिताः कुशलाः सर्वकार्येषु स्वामिकार्यपरायणाः देव्याभिप्रायबोध्यस्था चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ताः प्रतिब्रह्माण्डवर्तिनां प्राणिनां ताः समाचारं ज्ञानशक्त्या विदन्ति च तासां नामानि वक्ष्यामि मत्तः शृणु नृपोत्तमा अनङ्गकुसुमा प्रोक्ष्याप्त्यनङ्गकुसुमातुरा अनङ्गमदना तद्वदनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परम् शशिरेखा च गगनरेखा चैव ततः परम् पाशाङ्कुशवराभीतिधरा अरुणविग्रहा विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणं मुक्ताशाला तदग्रभागे महामरकतो परः शालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि सदैव च षट्कोणमन्त्रविस्तीर्णं कोटस्था देवताः शृणुः पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः कुण्डिकाक्षगुणाभीति दण्डायुधधरः परः तदायुधधरा देवी गायत्री परदेवता वेदाः सर्वे मूर्तिमन्तः शस्त्राणि विविधानि च
स्मृतयच्च पुराणानि मूर्तिमन्ति वसन्ति ये ब्रह्मविग्रहा सन्ति गायत्री विग्रहाच्च ये व्याहृतीनां विग्रहाच्च ते नित्यं तत्र सन्ति रक्षः कोणे शङ्खचक्र गदाम्बुज कराम्बुजा सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये विष्णुविग्रहा सन्ति मत्स्यकूर्मा दयोऽखिलाः सावित्री विग्रहा ये च ते सर्वे तत्र सन्ति वायुकोणे परस्वक्षमालाभय वरान्वितः महारुद्रो वर्तेऽत्र सरस्वत्यपि तादृशी ये ये तु रुद्रवेदाः सुयैर्दक्षिणास्यादयो नृपा गौरीवेदाश्च ये सर्वते तत्र निवसन्ति चतुः षष्ट्यागमा ये च मे चान्येऽप्यागमाः स्मृताः ते सर्वे मूर्तिमन्तच्च तत्र वै निवसन्ति अग्निकोणे रत्नकुम्भं तथा मणिकरण्डकम् दधानो निजहस्ताभ्यां कुबेरो धनदायकः नानावीधिसमायुक्तो महालक्ष्मी समन्वितः देव्या निधिपतिस्त्वास्ते सगुणैः परिवेष्टितः वारुणे तु महाकोणे मदनोरति संयुतः पाशाङ्कुशधनुर्बाणधरो नित्यं विराजते शृङ्गारमूर्तिमन्तस्तु तत्र सन्निहिताः सदा ईशानकोणे विघ्नेशो नित्यं पुष्टिसमन्वितः पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते विभूतयो गणेशस्य यायाः सन्ति नृपोत्तमा ताः सर्वनिवसन्त्यत्र महेश्वर्य समन्विताः प्रतिब्रह्माण्डसंस्थानां ब्रह्मादीनां समश्चयः ये ते ब्रह्मदयः प्रोक्ताः सेवन्ते जगदीश्वरीं महामारकतस्याग्रे शतयोजनदैर्घ्यवान् प्रवालासाल्योऽस्त्यपरः कुङ्कुमारुणविग्रहः मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानां स्वामिन्यः पञ्च सन्ति च हृल्लेखा गगनारक्ता चतुर्थी तु कराळिका महोच्छुष्मा पञ्चमी च पञ्चभूतसमप्रभाः पाशाङ्कुशवराभीतिधारिण्यो पितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालसालदग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महाशालोऽस्ति भूमिपा तत्र चाम्नाया देवीनां सदानानि बहून्यपि नवरत्नमयान्येव तडागाच्च सरसांसि च श्रीदेव्या एव ताराः शूयस्ते तत्र निवसन्ति महाविद्या महावेदाः सन्ति तत्रैव भूमिपा निजावरणदेवेभिर्निजभूषणवाहनैः सर्वदेव्यो विराजन्ते कोटिसूर्यसमप्रभाः सप्तकोटिमहामन्त्रदेवताः सन्ति तत्र हि नवरत्नमयादग्रे चिन्तामणिगृहं महत् तत्रत्यं वस्तुमात्रं तु चिन्तामणि विनिर्मितम्
सूर्योद्गारोपलैस्तद्वच्चन्द्रोद्गारोपलैस्तदा विद्युत्प्रभोपलैः स्तम्भाः कल्पितास्तु सहस्रशः येषां प्रभाभिरन्तस्थं वस्तु किञ्चिन्न दृश्यते। इति श्रीदेवी भागवते महापुराणे द्वादशस्कन्धे एकादशोऽध्यायः।